Yes.
नमो नमो महद्भ्यो अर्वागेभ्यश्च वो नमः नमस्तच्छवियो राधकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमो निभादेभ्यः पुण्यश्रेभ्यश्च वो नमो नमः स्वामिभ्यो मृगायुभ्यश्च वो नमो नमः स्वाभ्यः स्वापादिभ्यश्च वो नमो नमो भावाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कापर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च सिद्धिविष्टाय च नमो मेरुश्रमाय चेकोमते च नमो ऋषभाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्धाय च सप्रदे च नमो याय च प्रथमाय च नमः सवे च चिराय च नमः शीघ्राय च शिव्याय च नमः पूर्ण्याय च वसन्याय च नमो नादेयाय च